कवचं भैरवाच शृणु देवी प्रवक्षयामि कवचं सर्वसिद्धिदम् आद्याय महाविद्यायाः सर्वाभीष्टफलप्रदम् कवचस्य ऋषिर्देवी सदाशिवैतेरितः छन्दो अनुष्टुपदेवता च महाविद्या प्रकीर्तितः धर्मार्थकाममोक्षणां विनियोगश्च साधने अहंकारः पातु शीर्षे मां कामबीजं तथा हृद रमाबीजं सदा पातु नाभौ गुह्ये चापादयोः ललाटे सुंदरी पातु ग्रामाम कंठदेशतः भगमाला सर्वगात्रे लिंगे चैतन्य रूपिणी पूर्वे मामुपातु वाराही ब्रह्माणी दक्षिणे तथा उत्तरे वैष्णवी पातु चेन्द्राणी पश्चिमे अवतु माहेश्वरी च आग्नेयां नैऋत्यते कमला तथा वाप्यां पातु कौमारी चामुण्डा हि सखे अवतु इदं कवचं ज्ञात्वा महाविद्यां चायो जपेत न फलं जायते तस्य कल्पकोटिशतैरपि इति रुद्रयामले महाविद्या कवचं समाप्ति। बोलिए श्री महाविद्या माता की जय, जगदम्बा माता की जय।